श्रीवाराही द्वादशनामस्तोत्रम्। अस्य श्रीवाराही द्वादशनामस्तोत्रस्य अश्वानन ऋषिः, अनुष्टुप् छन्दः, श्रीवाराही देवता, श्रीवाराही प्रसादसिद्ध्यर्थं सर्वसङ्कटहरण जपे विनियोगः। हयग्रीव उवाच, शृणु द्वादशनामानि तस्या देव्याः घटोद्भवा, यथा कर्णनमात्रेण प्रसन्ना सा भविष्यति। पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी, तथा समयसङ्केता वाराही पोत्रिणी शिवा, वार्ताली च महासेना आज्ञाचक्रेश्वरी तथा, अरिघ्नी चेति सम्प्रोक्तं नाम द्वादशकं मुने। नाम द्वादशकाभिख्य वज्रपञ्जरमध्यगः, सङ्कटे दुःखमाप्नोति न कदाचन मानवः। एतैर्नामभिरभ्रस्थाः सङ्केतां बहुतुष्टुवुः, तेषामनुग्रहार्थाय प्रचचाल च सा पुनः। ॐ श्रीवाराही देव्यै नमः।